ईदम स्वातनं गन्धपुष्पबिल्वपत्रं शिवादि पंचदेवतार्पणम् एतत्पदं एष धूपं शिवादि पंचदेवतार्पणम् एष दीपं शिवादि पंचदेवतार्पणम् एतत् नैवेद्यं शिवादि पंचदेवतार्पणम् प्रणमामं शिवादि पंचदेवतार्पणम् ईदम स्वातनं गन्धपुष्पबिल्वपत्रं ओम आदित्यदिनवग्रहणम् ईदम स्वातनं गन्धपुष्प ओम आदित्यदिनवग्रहणम् एतत्पदं आदित्यदिनवग्रहणम् एष धूपं आदित्यदिनवग्रहणम् एष दीपं आदित्यदिनवग्रहणम् एतत् नैवेद्यं आदित्यदिनवग्रहणम् पार्थजलं आदित्यदिनवग्रहणम् आचमनीजलं आदित्यदिनवग्रहणम् प्रणमामं आदित्यदिनवग्रहणम् ईदम स्वातनं गन्धपुष्प बिल्वपत्रं इंद्रादिदशदिक्पालग्रहणम् ईदम स्वातनं गन्धपुष्प ओम इंद्रादिदशदिक्पालग्रहणम् एतत्पदं इंद्रादिदशदिक्पालग्रहणम् एष धूपं एष दीपं इंद्रादिदशदिश गन्धं इंद्रादिदशदिक्पालग्रहणम् ईदमर्घं इंद्रादिदशदिक्पालग्रहणम् एतत् नैवेद्यं ओम इंद्रादिदशदिक्पालग्रहणम् पार्थजलं इंद्रादिदशदिक्पालग्रहणम् आचमनीजलं इंद्रादिदशदिक्पालग्रहणम् प्रणमामं इंद्रादिदशदिक्पालग्रहणम् ईदम स्वातनं गन्धपुष्प ओम कल्लादिदशमहाविद्यार्पणम् एतत्पदं ओम कल्लादिदशमहाविद्यार्पणम् एष धूपं एष दीपं ओम कल्लादिदशमहाविद्यार्पणम् एष गन्धं ओम कल्लादिदशमहाविद्यार्पणम् ईदमर्घं ओम कल्लादिदशमहाविद्यार्पणम् एतत् नैवेद्यं ओम कल्लादिदशमहाविद्यार्पणम् प्रणमामं कल्लादिदशमहाविद्यार्पणम् ईदम स्वातनं तुलसीपत्रं ऐं गुं गुरुवे नमः ईदम स्वातनं गन्धपुष्प ऐं गुं गुरुवे नमः एतत्पदं ऐं गुं गुरुवे नमः एष धूपं गुरुवे नमः एष दीपं ऐं गुं गुरुवे नमः एतत् नैवेद्यं ऐं गुं गुरुवे नमः पानार्थम् आचमनीजलं गुरुवे नमः प्रणमामं ऐं गुं गुरुवे नमः।